वटविटपि समीपे भूधराणां तृष्णया परिवृढपवने व्यापी आकाशमेकम् सुखमतिशयलुब्धो ब्रह्मलोकं प्रयान्तम् नमयत् न च न निद्रान्न कुर्वते स्मै बाल्याद्येषु गतिषु नानाविधास्वप्यसङ्गे निष्कम्पेयं समेति ब्रह्म तत्त्वं दृढेव यत्नेनालैसर्गिकेऽस्मिन् धारणाध्यानयोगे श्रीमद्गुरुं नमामि श्रीदक्षिणामूर्तिमूर्तिम् चित्रं वदतरुमूले वृद्धा शिष्या गुरुर्युवा गुरोरस्त्यन्यत्वं शिवमहिम्नो भक्तिचित्ते स्वामिन्नंस्ते नतवरमुखे व्योमके शान्तदक्षे क्षेमं मे देहि भक्त्या ब्रह्मनिष्ठा स्म नित्यम् नानाचित्रघटोदरस्थितमजरं ज्योतिसमन्तात्कृत्स्नं ज्ञानेनैकेन स्फुरति बहिरन्तरब्रह्म तदेव यस्यैव स्पन्दनं योगिनो विदुः सकलमतः तं नित्यं वन्देऽहं तपनिमहरं दक्षिणामूर्तिदेवम् नाशकालवस्तु परिचिन्नं चित्तं विचित्रं ज्ञानाद्भिन्नं तत्त्वमहमिति निश्चित्य सहसा ज्ञानं यस्य प्रसादात् स्फुरति निखिलं ब्रह्ममयमित्ययं नमामि श्रीदक्षिणामूर्तिमहं मोक्षसाधनम् रहसि निरूपितार्थं येन दृष्टं समात्रा स्वमहिमनि सदानन्दे ब्रह्मणि शुद्धे नित्यस्मिन् पूर्णे सोबरणविदो नित्यमुच्चैरुदन्ते देवेशं वन्देऽहं दक्षिणामूर्तिं प्रसन्नम् सर्वात्मानं सर्वगतमनन्यं च नानात्वशून्यं ज्ञानोपेतं नित्यसमं निश्चलभेदं यस्यैतज्ज्ञानदृष्ट्या त्रिगुणरहितं संसं नमामि दक्षिणामूर्तिं भिन्नमनसः ज्ञानानन्दं पवित्रं परमसुखकरं ब्रह्मपुरं वासद्भूमिस्त्रिभुवनवपुः सत्त्विदन्ते तथान्ये स्वात्माभासं सम्प्रकटरसमितं योगिनस्तं प्रपद्ये दक्षिणामूर्तिं देहं परमकरुणयाराधयेऽहम् वटविटपि समीपे भूधराणां तृष्णया परिरूढपवने व्यापी आकाशमेकम् सुखमतिशयलुब्धो ब्रह्मलोकं प्रयान्तम् नमयत् न च न निद्रान्न कुर्वते स्मै बाल्याद्येषु गतिषु नानाविधास्वप्यसङ्गे निष्कम्पेयं समेति ब्रह्म तत्त्वं दृढेव यत्नेनालैसर्गिकेऽस्मिन् धारणाध्यानयोगे श्रीमद्गुरुं नमामि श्रीदक्षिणामूर्तिमूर्तिम् चित्रं वदतरुमूले वृद्धा शिष्या गुरुर्युवा गुरोरस्त्यन्यत्वं शिवमहिम्नो भक्तिचित्ते स्वामिन्नंस्ते नतवरमुखे व्योमके शान्तदक्षे क्षेमं मे देहि भक्त्या ब्रह्मनिष्ठा स्म नित्यम् नानाचित्रघटोदरस्थितमजरं ज्योतिसमन्तात्कृत्स्नं ज्ञानेनैकेन स्फुरति बहिरन्तरब्रह्म तदेव यस्यैव स्पन्दनं योगिनो विदुः सकलमतः तं नित्यं वन्देऽहं तपनिमहरं दक्षिणामूर्तिदेवम् नाशकालवस्तु परिचिन्नं चित्तं विचित्रं ज्ञानाद्भिन्नं तत्त्वमहमिति निश्चित्य सहसा ज्ञानं यस्य प्रसादात् स्फुरति निखिलं ब्रह्ममयमित्ययं नमामि श्रीदक्षिणामूर्तिमहं मोक्षसाधनम् रहसि निरूपितार्थं येन दृष्टं समात्रा स्वमहिमनि सदानन्दे ब्रह्मणि शुद्धे नित्यस्मिन् पूर्णे सोबरणविदो नित्यमुच्चैरुदन्ते देवेशं वन्देऽहं दक्षिणामूर्तिं प्रसन्नम् सर्वात्मानं
सर्वगतमनन्यं च नानात्तशून्यं ज्ञानोपेतं नित्यसमं निश्चलभेदं यस्यैतज्ज्ञानदृष्ट्या त्रिगुणरहितं संसं नमामि दक्षिणामूर्तिं भिन्नमनसः ज्ञानानन्दं पवित्रं परमसुखकरं ब्रह्मपुरं वासद्भूमिस्त्रिभुवनवपुः सत्त्विदन्ते तथान्ये स्वात्मा भासं सम्प्रकटरसमितं योगिनस्तं प्रपद्ये दक्षिणामूर्तिं देहं परमकरुणयाराधयेऽहम् वटविटपि समीपे भूधराणां तृष्णया परिरूढपवने व्यापी आकाशमेकम् सुखमतिशयलुब्धो ब्रह्मलोकं प्रयान्तम् न मयत् न च न निद्रान्न न कुर्वते स्मै बाल्याद्येषु गतिषु नानाविधास्वप्यसङ्गे निष्कम्पेयं समेति ब्रह्म तत्त्वं दृढेव यत्नेनालैसर्गिकेऽस्मिन् धारणाध्यानयोगे श्रीमद्गुरुं नमामि श्रीदक्षिणामूर्तिमूर्तिम् चित्रं वदतरुमूले वृद्धः शिष्या गुरुर्युवा गुरोरस्त्यन्यत्वं शिवमहिम्नो भक्तिचित्ते स्वामिन्नंस्ते नतवरमुखे व्योमके शान्तदक्षे क्षेमं मे देहि भक्त्या ब्रह्मनिष्ठास्मनित्यम् नानाचित्रघटोदरस्थितमजरं ज्योतिसमन्तात्कृत्स्नं ज्ञानेनैकेन स्फुरति बहिरन्तरब्रह्म तदेव यस्यैव स्पन्दनं योगिनो विदुः सकलमतः तं नित्यं वन्देऽहं तपनिमहरं दक्षिणामूर्तिदेवं नाशकालवस्तु परिचिन्नं चित्तं विचित्रं ज्ञानाद्भिन्नं तत्त्वमहमिति निश्चित्य सहसा ज्ञानं यस्य प्रसादात् स्फुरति निखिलं ब्रह्ममयमित्ययं नमामि श्रीदक्षिणामूर्तिमहं मोक्षसाधनम् रहसि निरूपितार्थं येन दृष्टं समात्रा स्वमहिमनि सदानन्दे ब्रह्मणि शुद्धे नित्यस्मिन् पूर्णे स्वभरणविदो नित्यमुच्चैरुदन्ते देवेशं वन्देऽहं दक्षिणामूर्तिं प्रसन्नम् सर्वात्मानं सर्वगतमनन्यं च नानात्तशून्यं ज्ञानोपेतं नित्यसमं निश्चलभेदं यस्यैतज्ज्ञानदृष्ट्या त्रिगुणरहितं संसं नमामि दक्षिणामूर्तिं भिन्नमनसः ज्ञानानन्दं पवित्रं परमसुखकरं ब्रह्मपुरं वासद्भूमिस्त्रिभुवनवपुः सत्त्विदन्ते तथान्ये स्वात्मा भासं सम्प्रकटरसमितं योगिनस्तं प्रपद्ये दक्षिणामूर्तिं देहं परमकरुणयाराधयेऽहम् वटविटपि समीपे भूधराणां तृष्णया परिरूढपवने व्यापी आकाशमेकम् सुखमतिशयलुब्धो ब्रह्मलोकं प्रयान्तम् न मयत् न च न निद्रान्न न कुर्वते स्मै बाल्याद्येषु गतिषु नानाविधास्वप्यसङ्गे निष्कम्पेयं समेति ब्रह्म तत्त्वं दृढेव यत्नेनालैसर्गिकेऽस्मिन् धारणाध्यानयोगे श्रीमद्गुरुं नमामि श्रीदक्षिणामूर्तिमूर्तिम् चित्रं वदतरुमूले वृद्धः शिष्या गुरुर्युवा गुरोरस्त्यन्यत्वं शिवमहिम्नो भक्तिचित्ते स्वामिन्नंस्ते नतवरमुखे व्योमके शान्तदक्षे क्षेमं मे देहि भक्त्या ब्रह्मनिष्ठास्मनित्यम् नानाचित्रघटोदरस्थितमजरं ज्योतिसमन्तात्कृत्स्नं ज्ञानेनैकेन स्फुरति बहिरन्तरब्रह्म तदेव यस्यैव स्पन्दनं योगिनो विदुः सकलमतः तं नित्यं वन्देऽहं तपनिमहरं दक्षिणामूर्तिदेवम्
व्यासकालवस्तु परिचिन्नं चित्तं विचित्रं ज्ञानाद् भिन्नं तत्त्वमहमिति निश्चित्य सहसा ज्ञानं यस्य प्रसादात् स्फुरति निखिलं ब्रह्ममयमित्ययं नमामि श्रीदक्षिणामूर्तिमहं मोक्षसाधनम् रहसि निरूपितार्थं येन दृष्टं समात्रा स्वमहिमनि सदानन्दे ब्रह्मणि शुद्धे नित्यस्मिन् पूर्णे स्वभरणविदो नित्यमुच्चैरुदन्ते देवेशं वन्देऽहं दक्षिणामूर्तिं प्रसन्नम् सर्वात्मानं सर्वगतमनन्यं च नानात्वशून्यं ज्ञानोपेतं नित्यसमं निश्चलभेदं यस्यैतज्ज्ञानदृष्ट्या त्रिगुणरहितं संसं नमामि दक्षिणामूर्तिं भिन्नमनसः ज्ञानानन्दं पवित्रं परमसुखकरं ब्रह्मपुरं वासद्भूमिस्त्रिभुवनवपुः सत्त्विदन्ते तथान्ये स्वात्माभासं सम्प्रकटरसमितं योगिनस्तं प्रपद्ये दक्षिणामूर्तिं देहं परमकरुणयाराधयेऽहम् वटविटपि समीपे भूधराणां तृष्णया परिरूढपवने व्यापी आकाशमेकम् सुखमतिशयलुब्धो ब्रह्मलोकं प्रयान्तम् न मयत् न च न निद्रान्न कुर्वते स्मै बाल्याद्येषु गतिषु नानाविधस्वप्यसङ्गे निष्कम्पेयं समेति ब्रह्म तत्त्वं दृढेव यत्नेनालैसर्गिकेऽस्मिन् धारणाध्यानयोगे श्रीमद्गुरुन् नमामि श्रीदक्षिणामूर्तिमूर्तिम् चित्रं वटतरुमूले वृद्धा शिष्या गुरुर्युवा गुरोरस्तन्यत्वं शिवमहिम्नो भक्तिचित्ते स्वामिन् नमस्ते नतवरमुखे व्योमके शान्तदक्षे क्षेमं मे देहि भक्त्या ब्रह्मनिष्ठा नित्यम् नानाचित्रघटोदरस्थितमजरं ज्योतिसमन्तात् कृत्स्नं ज्ञानेनैकेन स्फुरति बहिरन्तरब्रह्म तदेव यस्यैव स्पन्दनं योगिनो विदुः सकलमता तं नित्यं वन्देऽहं तपनिवारं दक्षिणामूर्तिदेवं व्यासकालवस्तु परिचिन्नं चित्तं विचित्रं ज्ञानाद् भिन्नं तत्त्वमहमिति निश्चित्य सहसा ज्ञानं यस्य प्रसादात् स्फुरति निखिलं ब्रह्ममयमित्ययं नमामि श्रीदक्षिणामूर्तिमहं मोक्षसाधनम् रहसि निरूपितार्थं येन दृष्टं स्वमात्रा स्वमहिमनि सदानन्दे ब्रह्मणि शुद्धे नित्यस्मिन् पूर्णे सभरणमिदो नित्यमुच्चैरुदन्ते देवेशं वन्देऽहं दक्षिणामूर्तिं प्रसन्नम् ज्ञानोपेतं नित्यसमं निश्चलभेदं यस्यैव ज्ञानदृष्ट्या त्रिगुणरहितं समं नमामि दक्षिणामूर्तिं भिन्नमनसः ज्ञानानन्दं पवित्रं परमसुखकरं ब्रह्मपुरं भास्वद्भूमिस्त्रिभुवनवपुः सद्विदन्ते तथान्ये स्वात्माभासं सप्रकटरसमितं योगिनस्तं प्रपद्ये दक्षिणामूर्तिं देवं परमकरुणया आराधयेऽहम्